ॐ अथासने दृढे योगी वशीहितमिताशनः गुरुपदिष्टमार्गेण प्राणायामान् समभ्यसेत्। चले वाते चले चित्तं निश्चले निश्चलं भवेत्। योगी स्थाणुत्वमाप्नोति ततो वायुं निरोधयेत्। यावद्वायुः स्थितो देहे तावज्जीवनमुच्यते। मरणं तस्य निष्क्रान्तिः ततो वायुं निरोधयेत्। मलाकलासु नाडीषु मारुतो नैव मध्यगः। कथं स्यादुन्मनीभावः कार्यसिद्धिः कथं भवेत्। शुद्धमेति यदा सर्वं नाडीचक्रं मलाकुलं तदैव जायते योगी प्राणसंग्रहणे क्षमः। प्राणायामं ततः कुर्यान्नित्यं सात्विकया धिया यथा सुषुम्णनाडीस्था मलः शुद्धिं प्रयान्ति च। बद्धपद्मासनो योगी प्राणं चन्द्रेण पूरयेत्। धारयित्वा यथाशक्ति भूयः सूर्येण रेचयेत्। प्राणं सूर्येण चाकृष्य पूरयेदुदरं शनैः। विधिवत् कुम्भकं कृत्वा पुनश्चन्द्रेण रेचयेत्। येन त्यजेत्तेन पीत्वा धारयेदतिरोधतः। रेचयेच्च ततोऽन्येन शनैरेव न वेगतः। प्राणं चेदीडया पीबेन्नियमितं भूयोऽन्यथा रेचयेत्। पीत्वा पिङ्गलया समीरणमथो बद्धा त्यजेद्वामया। सूर्यचन्द्रमसोरनेन विधिनाभ्यासं सदा तन्वतां। शुद्धनाडीगणा भवन्ति यामिनां मासत्रयादूर्ध्वतः। प्रातर्मध्यन्दिने सायं अर्धरात्रे च कुम्भकान् शनैरशीतिपर्यन्तं चतुर्वारं समभ्यसेत्। कनीयसी भवेत् स्वेद कम्पो भवति मध्यमे। उत्तमे स्थानमाप्नोति ततो वायुं निबन्धयेत्। जलेन श्रमजातेन गात्रमर्दनमाचरेत्। दृढता लघुता चैव तेन गात्रस्य जायते। अभ्यासकाले प्रथमे शस्तं क्षीराज्यभोजनं ततोऽभ्यासे दृढीभूतेन तादृङ्नियमग्रः। यथा सिंहो गजो व्याघ्रो भवेद्वश्यः शनैः शनैः तथैव सेवितो वायुरन्यथा हन्ति साधकम्। प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत्। अयुक्ताभ्यासयोगेन सर्वरोगसमुद्भवः। हिक्काश्वासस्य काशश्च शिरः कर्णाक्षिवेदनः भवन्ति विविधाः रोगाः पवनस्य प्रकोपतः। युक्तं युक्तं त्यजेद्वायुं युक्तं युक्तं च पूरयेत्। युक्तं युक्तं च बध्नीयादेवं सिद्धिमवाप्नुयात्। यदा तु नाडीशुद्धिः स्यात् तथा चिह्नानि बाह्यतः। कायस्य कृशता कान्तिः तदा जायते निश्चितम्। यथेष्टं धारणं वायोरनलस्य प्रदीपनं नादाभिव्यक्तिरारोग्यं जायते नाडीशोधनात्। मेदः श्लेष्माधिकः पूर्वं षट्कर्माणि समाचरेत्। अन्यस्तु नाचरेत्तानि दोषाणां समभावतः। धौतिर्वस्ति तथा नेतिः त्राटकं नालिकं तथा कपालभातिश्चैतानि षट्कर्माणि प्रचक्षते। कर्म षट्टकमिदं गोप्यं घटशोधनकारकं। विचित्रगुणसन्धाय पूज्यते योगिपुङ्गवः। तत्र धौतिः चतुरङ्गुलविस्तारं हस्तपञ्चदशायतं। गुरूपदिष्टमार्गेण सिक्तं वस्त्रं शनैर्ग्रसेत्। पुनः प्रत्याहरेच्चैतदुदितं धौतिकर्म तत्। कासश्वासप्लीहकुष्ठं कफरोगाश्च विंशतिः। धौतिकर्म प्रभावेण प्रयान्त्येव न संशयः। अथ वस्तिः नाभिदग्नजलेपायौ न्यस्तनालोत्कटासनः। आधारकुञ्चनं कुर्यात् क्षालनं वस्तिकर्म तत्। गुल्मप्लीहोदरं चापि वातपित्तकफोद्भवः। वस्तिकर्म प्रभावेण क्षीयन्ते सकलामयः। धान्त्वाद्रियान्तःकरणप्रसादं दधाच्च कान्तिं दहनप्रदीप्तम् अशेषदोषोपचयं निहन्यात्। अभ्यस्यमानं जलवस्तिकर्म। अथ नेतिः सूत्रं वितस्ति सुस्निग्धं नासनाले प्रवेशयेत्। मुखान्निर्गमयेच्चैषा नेतिः सिद्धैर्निगद्यते। कपालशोधिनी चैव दिव्यदृष्टिः प्रदायिनी। जत्रूर्ध्वजातरोगौघं नेतिराशु निहन्ति च। अथ त्राटकं
निरीक्षेन्निश्चलदृशा सूक्ष्मलक्ष्यं समाहितः अश्रुसम्पातपर्यन्तमाचार्यैस्त्राटकं स्मृतं मोचनं नेत्ररोगाणां तन्द्रादीनां कपाटकं यत्नस्त्राटकं गोप्य यथा हाटकपेटकम् अथ नौलिः अमन्दावर्तवेगेन तुन्दं सव्यापसव्यतः नतांसो भ्रामयेदेषा नौलिः सिद्धैः प्रशस्यते मन्दाग्निसन्दीपनपाचनादि सन्धापिकानन्दकरी सदैव अशेषदोषमयशोषणी च हठक्रिया मौलिरियं च नौलिः अथ कपालभातिः भस्रावलोहकारस्य रेचपूरौ ससम्भ्रमौ कपालभातिरविख्याता कफदोषविशोषणी षट्कर्मनिर्गतस्थौल्यकफदोषमलादिकः प्राणायामं ततः कुर्यादनायासेन सिद्ध्यति प्राणायामैरेव सर्वे प्रशुष्यन्ति मला इति आचार्याणां तु केषाञ्चिदन्यत्कर्म न सम्मतम्। अथ गजकर्णी उदरगतपदार्थमुद्वमन्ति पवनमपानमुदीर्य कण्ठनाले क्रमपरिचयवश्य नाडीचक्रा गजकर्णीति निगद्यते हठज्ञैः ब्रह्मादयोऽपि त्रिदशः पवनाभ्यासतत्परः अभूवन्नन्तकभ्यात्तस्मात्पवनमभ्यसेत् यावद्बद्धो मरुद्देशे यावच्चित्तं निराकुलं यावद्दृष्टिर्भ्रुवोर्मध्ये तावत्कालभयं कुतः विधिवत् प्राणसंयामैर्नाडीचक्रे विशोधिते सुषुम्ना वदनं भित्त्वा सुखाद्विशति मारुतः अथ मनोन्मनि मारुते मध्यसञ्चारे मनः स्थैर्यं प्रजायते यो मनस्तु स्थिरीभावः सैवावस्था मनोन्मनि ततसिद्धये विधानघ्याश्चित्रान् कुर्वन्ति कुम्भकान् विचित्रकुम्भकाभ्यासाद्विचित्रां सिद्धिमाप्नुयात् अथ कुम्भकभेदः सूर्यभेदनमुज्जायी शीतकारी शीतली तथा भस्त्रिका भ्रामरी मूर्छा प्लाविनित्यष्टकुम्भकः पूरकान्ते तु कर्तव्यो बन्धुजालन्धराभिधः कुम्भकान्ते रेचकादौ कर्तव्यस्तुड्डियानकः अधस्तात्कुञ्चनेनाशु कण्ठसङ्कोचने कृते मध्यपश्चिमतानेन स्यात् प्राणो ब्रह्मनाडिगः अपानमूर्ध्वमुत्थाप्य प्राणं कण्ठादधो नयेत् योगी जराविमुक्तः सन् षोडशाब्दवया भवेत् अथ सूर्यभेदनम् आसने सुखदे योगी बद्धचैवासनं ततः दक्षनाड्या समाकृष्य बहिस्थं पवनं शनैः आकेशादानखाग्राच्च निरोधावधि कुम्भयेत् ततः शनैः सव्यनाड्या रेचयेत् पवनं शनैः कपालशोधनं वातदोषघ्नं कृमिदोषहृत् पुनः पुनरिदं कार्यं सूर्यभेदनमुत्तमम् अथ उज्जायी मुखसंयम्य नाडीभ्यामाकृष्य पवनं शनैः यथा लगति कण्ठात्तु हृदयावधि सस्वनं पूर्ववत् कुम्भयेत् प्राणं रेचयेदीदया तथा श्लेष्मदोषहरं कण्ठे देहानलविवर्धनं नाडीजलोदराधातुगतदोषविनाशनं गच्छता तिष्ठता कार्यमुज्जायाख्यं तु कुम्भकम् अथ शीतकारी शीतकां कुर्यात् तथा वक्त्रे घ्राणेनैव विजृम्भिकाम् एवमभ्यासयोगेन कामदेवो द्वितीयकः योगिनी चक्रसंस्मान्य सृष्टिसंहारकारकः नैक्षुधा न तृषा निद्रा नैवलस्यं प्रजायते भवेत् सत्वं च देहस्य सर्वोपद्रववर्जितः अनेन विधिना सत्यं योगीन्द्रो भूमिमण्डले अथ शीतली जिह्वया वायुमाकृष्य पूर्ववत् कुम्भसाधनं शनकैर्घ्राणरन्ध्राभ्यां रेचयेत् पवनं सुधिः गुल्मप्लीहादिकान्नोग्रान् ज्वरं पित्तं क्षुधां तृषां विषाणि शीतली नाम कुम्भिकेयं निहन्तिः अथ भस्त्रिका ऊर्वोरुपरि संस्थाप्य शुभे पादतले उभे पद्मासनं भवेदेतत् सर्वपापप्रणाशनं सम्यक् पद्मासनं बद्धा समग्रीवोदरः सुधिः मुखं संयम्य यत्नेन प्राणं घ्राणेन रेचयेत् यथा लगति हत्कण्ठे कपालावधि सस्वनं
वेगेन पूरयेच्चापि हृत्पद्मावधिमारुतं पुनर्विरेचयेत्त्वत्पूरयेच्च पुनः पुनः यथैव लोहकारेण भस्रवेगेन चाल्यते तथैव स्वशरीरस्थं चालयेत् पवनं धिया यदा श्रमो भवेद्देहे तदा सूर्येण पूरयेत् यथोदरं भवेत् पूर्णमलिनेन तथा लघु धारयेन्नासिकां मध्या तर्जनीभ्यां विना दृढं विधिवत् कुम्भकं कृत्वा रेचयेदीडयानिलं वातपित्तश्लेष्महरं शरीराग्निविवर्धनं कुण्डलीबोधकं क्षिप्रं पवनं सुखदं हितं ब्रह्मनाडीमुखे संस्थय कफाद्यर्गलनाशनं सम्यग् गात्रसमुद्भूतग्रन्थित्रयविभेदकं विशेषेणैव कर्तव्यं भस्राख्यं कुम्भकं त्विदम्। अथ भ्रामरी वेगाद्घोषं पूरकं भृङ्गनादं भृङ्गिनादं रेचकं मन्दमन्दं योगीन्द्राणमेवमभ्यासयोगाच्चित्ते जाता काचिदानन्दलीला। अथ मूर्छा पूरकान्ते गाढतरं बद्धा जालन्धरं शनैः रेचयेत् मूर्छाख्येयं मनोमूर्छा सुखं प्रदा। अथ प्लाविनी अन्तः प्रवर्तितोदार मारुतापूरितोदरः पयस्य गाधेऽपि सुखात् प्लवते पद्मपत्रवत् प्राणायामस्त्रिधा प्रोक्तो रेचपूरककुम्भकैः सहितः केवलश्चेति कुम्भको द्विविधो मतः यावत् केवलसिद्धिः स्यात् सहितं तावदभ्यसेत् रेचकं पूरकं मुक्त्वा सुखं यद्वायुधारणं प्राणायामोऽयमित्युक्तः स वै केवलकुम्भकः कुम्भके केवले सिद्धे रेचपूरकवर्जिते न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते शक्तः केवलकुम्भेन यथेष्टं वायुधारणात् राजयोगपदं चापि लभते नात्र संशयः कुम्भकात् कुण्डलीबोधः कुण्डलीबोधतो भवेत् अनर्गला सुषुम्ना च हठसिद्धिश्च जायते हठं विना राजयोगो राजयोगं विना हठः न सिद्ध्यति ततो युग्ममानिष्पत्तिः समभ्यसेत् कुम्भकः प्राणरोधान्ते कुर्याच्चित्तं निराश्रयम् एवमभ्यासयोगेन राजयोगपदं व्रजेत् वपुः कृशत्वं वदने प्रसन्नता नादस्फुटत्वं नयने सुनिर्मले अरोगता बिन्दुजयोग्निदीपनं नाडीविशुद्धिर्हठसिद्धिलक्षणम्। ॐ